षष्ठमस्तबकम्। हर्तारिशशिकीर्तेः कर्तारो नवभासां भर्तारो मम सन्तु स्कन्दाम्बादरहासाः। दिग्वल्लीष्वति शुभ्रां कुर्वन्तः कुसुमर्धिं भूयासुस्तव भूत्यै मन्मातुः स्मितलेशाः। एकश्चेतव शक्तो ब्रह्माण्डस्य भवाय वर्गप्रेयसि हासः किं स्तोत्रं तव भूयः। उद्याने वियधाख्ये कालित्वां विहरन्तीं गोलैः कन्दुककल्पैरल्पावाक्किमुमाति। कः क्रीडाभवनं ते कः कार्यालय एषः पृथ्वीयं बहुलान्ना मातर्भोजनशाला। बुद्धीनामसि दात्री सिद्धीनामसि नेत्री वीर्याणामसि पेटी कार्याणामसि धाटी। विद्यानामसि भावो हृद्यानोमसि हावः देवानामसि लीला दैत्यानामसि हेला। ग्रन्थॄणामसि चेष्टा स्थाणूनामसि निष्ठा लोकानामसि मूलम् लोकादेरसि जालम्। देवी व्यापकतेजः शक्तिः सत्त्वविचारे अत्यन्तं सुकुमारी नारी मूर्तिविचारे। क्वज्योतिर्हतस्माद् आकाशादपि भूयः तत्सर्वं विनयन्ति तन्वङ्गी क्वनु नारी। देवेन्द्राय विभुत्वं सूर्योऽस्रसहस्रम् ऊष्माणं दहनाय ज्योत्स्नामोषधिराजे। वातायामितवीर्यं विस्तारं गगनाय सान्द्रत्वं वसुधायै तोयाय द्रवभावम्। महाभाग्यमपारं कोटिभ्यो विबुधानां चित्राः काश्चन सिद्धिर्लक्षेभ्यो मनुजानां। स्थाणुभ्यो धृतिशक्तिं गन्धृभ्यो गतिशक्तिं कस्माच्चिन्निजकोशात् एका देवी ददाना। आश्चर्यं विदधाना सर्वं वस्तु दधाना हन्तत्वं मम मातः काचित् कोमलगात्री। शोणीभारनतायां कास्याचित्तनुगात्र्यां ईदृक्ष्या यदि शक्तिः का वेतो ननु माया। रूपं ते तनुगात्रं वाणी ते मृदुनादा चापं ते मधुरेक्षः पाणिस्ते सुकुमारः। लोले लोचनयुग्मे भीरुत्वं प्रकटं ते ब्रह्माण्डं त्वदधीनं श्रद्धत्तामिह को वा। भ्रूभङ्गं कुरुषे चेत् मुग्धे गौरिमुखाब्जे भूतान्यपैबिभ्यत्येजेरन्नपि ताराः। शुद्धान्तेश्वरि शम्भोरिच्चा चेत्तव कापि घोराग्निस्तृणुगर्भात् घोराग्नेरपि शैत्यं। द्रष्टुं विश्वमपारं भारस्ते दयितस्यां कर्तुं कार्यमशेषं श्रीमातस्तव भारः। साक्षी केवलमीशः कर्तुं भर्तुं मुताहो हर्तुं वाखिलमम्बं त्वं साक्षी धृतदीक्षा। कारङ्कारमुमे यद् ब्रह्माण्डानि निहंसि तन्मन्ये सुरमान्ये बालैवाम्ब सदा त्वं। लीलोज्जीवितकाले रामे शङ्करशक्ते त्वत्पादार्चनसक्तं भक्तं मां कुरु शक्तम्। एताः पावनगन्धाः सर्वेश प्रमदेते हेरम्भो मदलेखाः सन्तोषाय भवन्तु। इति श्रीभगवान् महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृता उमासहस्रे षष्ठमस्तबकः।